श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 97तमः सर्गः। तथा तैः कृत्तगात्रैस्तु दशग्रीवेण मार्गणैः बभूव वसुधा तत्र प्रकीर्णा हरिभिः तदा। रावणस्याप्रसह्यं तं शरसम्पातमेकतः न सेकुः सहितुं दीप्तं पतङ्गाज्वलनं यथा। तेर्दिता निशितैर्बाणैः क्रोशन्तो विप्रदुद्रुवुः पावकार्चिः समाविष्टाः दह्यमाना यथा गजाः। प्लवङ्गानाम् अनीकानि महाभ्राणीव मारुतः स ययौ समरे तस्मिन् विधमन् रावणः शरैः। कदनं तरसा कृत्वा राक्षसेन्द्रो वनौकसाम् आससाद ततो युद्धे राघवं त्वरितस्तदा। सुग्रीवस्तान् कपीन् दृष्ट्वा भग्नान् विद्रवतो रणे गुल्मे सुषेणं निक्षिप्य चक्रे युद्धेऽद्भुतं मनः। आत्मनः सदृशं वीरः सतं निक्षिप्य वानरं सुग्रीवोऽभिमुखः शत्रुं प्रतस्थे पादपायुधः। पार्श्वतः पृष्ठतश्चास्य सर्वे यूथाधिपाः स्वयं अनुजहृर्महाशैलान् विविधांश्च महाद्रुमान्। सनर्दन् युधि सुग्रीवः स्वरेण महता महान् पातयन् विविधांश्चान्यान् जगामोत्तमराक्षसान्। ममन्थ च महाकायः राक्षसान् वानरेश्वरः युगान्तसमये वायुः प्रवृद्धान् अगमानिव। राक्षसानाम् अनीकेषु शैलवर्षं ववर्षः अश्मवर्षं यथा मेघः पक्षिसङ्घेषु कानने। कपिराजविमुक्तैस्तैः शैलवर्षैस्तु राक्षसाः विकीर्णशिरसः पेतुः निकृत्ता इव पर्वताः। अथ संक्षीयमाणेषु राक्षसेषु समन्ततः सुग्रीवेण प्रभग्नेषु पतत्सु निनदत्सु च विरूपाक्षः स्वकं नाम धन्वी विश्राव्य राक्षसः रथादाप्लुत्य दुर्धर्षः गजस्कन्धम् उपारुहत्। सतं विरदमारुह्य विरूपाक्षो महारथः विनदन् भीमनिर्ह्लादं वानरान् अभ्यधावत। सुग्रीवे सशरान् घोरान् विससर्ज चमूमुखे स्थापयामास चोद्विग्नान् राक्षसान् सम्प्रहर्षयन्। स तु विद्धः सितैर्बाणैः कपीन्द्रस्तेन रक्षसा चुक्रोध स महाक्रोधः वधे चास्य मनोदधे। ततः पादपमुद्धृत्य शूरः सम्प्रथनो हरिः
अभिपत्य जघानास्य प्रमुखे तु महागजम् स तु प्रहाराभिहतः सुग्रीवेण महागजः अपासर्पद्धनुर्मात्रम् निशसादननाद च गजात्तुमथितात्तूर्णम् अपक्रम्य स वीर्यवान् राक्षसोऽभिमुखः शत्रुम् प्रत्युद्गम्य ततः कपिम् आर्षभं चर्म खड्गम् च प्रगृह्य लघुविक्रमः भर्त्सयन्निव सुग्रीवम् आससाद व्यवस्थितम् स हि तस्याभिसङ्क्रुद्धः प्रगृह्य विपुलां शिलां विरूपाक्षाय चिक्षेप सुग्रीवो जलदोपमाम् सतां शिलाम् आपतन्तीं दृष्ट्वा राक्षसपुङ्गवः अपक्रम्य सुविक्रान्तः खड्गेन प्राहरत्तदा तेन खड्गप्रहारेण रक्षसा बलिना हतः मुहूर्तम् अभवद्वीरः विसङ्न इव वानरः स तदा सहसोत्पत्य राक्षसस्य महाहवे मुष्टिं संवर्त्य वेगेन पातयामास वक्षसि मुष्टिप्रहाराभिहतः विरूपाक्षो निशाचरः तेन खड्गेन संक्रुद्धः सुग्रीवस्य च मुमुखे कवचं पातयामास पद्भ्याम् अभिहतोपतत् स समुत्थाय पतितः कपिस्तस्य व्यसर्जयत् तलप्रहारम् अशनेः समानं भीमनिस्वनम् तलप्रहारं तद्रक्षः सुग्रीवेण समुद्यतं नैपुण्यान्मोचयित्वैनं मुष्टिनोरस्य ताडयत् ततस्तु संक्रुद्धतरः सुग्रीवो वानरेश्वरः मोक्षितं चात्मनो दृष्ट्वा प्रहारं तेन रक्षसा स ददर्शान्तरं तस्य विरूपाक्षस्य वानरः ततोऽन्यपातयत् क्रोधात् शङ्खदेशे महत्तलं महेन्द्राशनिकल्पेन तलेनाभिहतः क्षितौ पपातरुधिरक्लिन्नः शोणितं च समुद्वमन् श्रोतोभ्यस्तु विरूपाक्षः जलं प्रस्रवणादिव विवृत्तनयनं क्रोधात् सफेनं रुधिराप्लुतं ददृशुस्ते विरूपाक्षं विरूपाक्षतरं कृतम् स्फुरन्तं परिवर्तन्तं पार्श्वेन रुधिरोक्षितं करुणं च विनर्दन्तं ददृशुः कपयो रिपुम् तथा तु तौ संयति संप्रयुक्तौ तरस्विनौ वानरराक्षसानां बलार्णवौ सस्वनतुः सुभीमं महार्णवौ द्वाविव भिन्नवेलौ विनाशितं प्रेक्ष्य विरूपनेत्रं महाबलं तं हरिपार्थिवेन बलं समस्तं कपिराक्षसानाम् उन्मत्तगङ्गाप्रतिमं बभूव इति आर्षे
श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 97तमः सर्गः।